श्री गुरुभ्यो नमः। हरिः ओम्। न कर्मणा न प्रजया धनेन त्यागेनैते अमृतत्वमानशुः परेण नाकन्निहितं गुहायां विभ्राजते तज्ञतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परानन्दकाले परामृताः परिमुच्यन्ति सर्वे भद्रं विभावं परमेश्वभूतैः यत्पुण्डरीकं पुरमध्यसर्गस्थम् तत्रापि रग्रं गगनं विशोकस्तस्मिन् यतन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः